ओम श्री गुरुभ्यो नमः हरि ओम नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्यक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो अग्रयाय च प्रथमाय च नमः आशवे चाधिराज च नमः कीर्तिजाय च कीर्त्याय च नमः पूजाय नमस्तेजाय च कूल्याय च नमः आर्याय च नमः प्रकरणाय च शरणाय च नमः भाग्याय च नमः प्रकरणाय च शरणाय च नमः आचार्याय च भाग्याय च नमः शिष्याय च सैन्याय च नमः वितत्याय च प्रवाह्याय च